श्रीगुरुभ्यो नमः। सर्वेभ्यो नमस्काराः। अहम् अद्य सुवर्चलाश्वेतकेतूपाख्यानम् अधिकृत्य किञ्चित् वक्तुम् उत्सहे। महाभारते वेदोक्तविषयाणां महान् प्रभावः दृश्यते। कथम् इति चेत् उच्यते, वेदे बीजरूपेण याः कथाः वर्तन्ते, यानि पात्राणि वर्तन्ते, तेषां सम्पूर्णस्वरूपं महाभारते बहुषु स्थलेषु अस्माभिः द्रष्टुं शक्यते। उदाहरणार्थम् इन्द्रनमुचिसंवादः, सुवर्चलाश्वेतकेतूपाख्यानम्, उत्तरययातिकथा। वेदे नमुचिः असुरः वृत्रासुर इव इन्द्रः नमुचिम् अवदीत्। महाभारते तु नमुचेः पराजयादनन्तरम् इन्द्रः तं पृच्छति स्म, तव राज्यं नष्टं, त्वं पराजितः, कथम् इदानीमपि तव साम्यभावं वर्तते इति। तदा नमुचिः ब्रवीत्, अहं सुखदुःखादिद्वन्द्वातीतोऽस्मि इति। तस्मात् कारणात् मम साम्यभावं वर्तते इति। इत्थं नमुचेः ज्ञानं प्रदर्श्यते भगवता व्यासेन। तादृशम् अन्यत् उपाख्यानं सुवर्चलाश्वेतकेतूपाख्यानम्। तत्र प्रथमम् उपनिषदि श्वेतकेतोः पात्रं कथं वर्तते इति पश्यामः। श्वेतकेतोः उपाख्यानं छान्दोग्यश्रुतौ वर्तते, बृहदारण्यकोपनिषदापि साम्यम्। तत्र छान्दोग्ये तावत् षष्ठाध्याये गुरुकुलात् प्रत्यागतवन्तं श्वेतकेतुं तस्य पिता उद्दालक अरुणिः पृच्छति, येन अश्रुतं श्रुतं, येन अविज्ञातं विज्ञातं, तद् उपदिष्टोऽसि वा इति। नेत्याह श्वेतकेतुः। तदा क्रमेण ब्रह्मविद्याम् उपदिशति उद्दालकः तत्त्वमसि इति महावाक्यपर्यन्तम्। तस्यामेव श्रुतौ पञ्चमाध्याये श्वेतकेतोः प्रवाहणजैवालेः सभागमनं, ततः तस्य गर्वहरणम्, अनन्तरं पञ्चग्निविद्याप्राप्तिः उक्तमस्ति। इदानीं महाभारते प्रविशामः। तत्र आदिपर्वणि पाण्डुकुन्तीसंवादे श्वेतकेतोः नामनिर्देशः कृतः। तत्र पाण्डुवचनस्य प्रसङ्गः नियोगविषयः। पाण्डुवचनं पुराकाले तिर्यग्योनयः इव मनुष्येष्वपि स्त्रियः अनावृताः कामचारिण्यः च आसन्। कदाचित् श्वेतकेतोः समक्षं तस्य गृहम् आगत्य कश्चित् ब्राह्मणः तस्य मातुः पाणिं जग्राह। कुपितः श्वेतकेतुः तन्न चक्षमे। किमिदम् इति पितरम् अपृच्छत्। पिता एषः एव समूहे आचारः इत्यवदत्। ततः परं श्वेतकेतुः मनुष्याणां मध्ये गृहस्थाश्रमे स्त्रीपुंसयोः मर्यादाम् अस्थापयत्। इदानीम् अस्माकं प्रकृतविषयं प्रविशामः। शान्तिपर्वणि, मोक्षधर्मपर्वणि इदम् उपाख्यानं विद्यते। अत्र कुम्भकोणसंस्करणं मया उपयुज्यते। तत्र 24,200 अध्यायः सुवर्चलाश्वेतकेतूपाख्यानम्। उपाख्यानप्रसङ्गः कः? युधिष्ठिरः भीष्मम् अप्राक्षीत्। गृहस्थाश्रमे स्थित्वा कश्चित् द्वन्द्वान् पारङ्गतो वा ज्ञानी अभवत् वा इति। भीष्मः उत्तररूपेण उपाख्यानमिदं कथयति स्म। आसीत् सर्वशास्त्रकोविदस्य देवलस्य पुत्री सुवर्चला नाम कन्या। तस्याः विवाहम् उद्दिश्य देवलः चिन्ताम् अकरोत्। सुवर्चला पितरं प्रति रहस्याः, मम पतिः अन्धो भवेत्, सः अनन्दोऽपि भवेत्, एतादृशः एव मम पतिः भवितुमर्हति इति। देवलः तस्याः वचनं श्रुत्वा, अरे त्वम् उन्मत्तवत् भाषसे इति कथयति।
सुवर्चला तात नाहं उन्मत्ता भवान् येभ्यः दातुमिच्छति तान् आह्वयतु अहं तेष्वेकं वरयिष्यामि इति दार्ढ्येन अवदत्। देवलोऽपि तथैव अकरोत्। सर्वे तत्र आगत्य उत्तरम् अजानन्तः सुवर्चलां विनिन्द्य अगच्छन्। तदा कन्यायाः वृत्तान्तं श्रुत्वा श्वेतकेतुः नाम ऋषिपुत्रः तत्र आगत्य भद्रे अहं त्वदुक्तरीत्या अन्धः अनन्दः च इति अवदत्। सुवर्चलायाः प्रश्नः अपि तेन समाधीयते। कथं? केवलम् इन्द्रियज्ञानेन यः जानाति सः भूतान्धः। येन आत्मना इदं शरीरं वीक्ष्यते तत् सत्यं चक्षुः वर्तते। तस्मात् भूतान्धोऽपि अहम् आत्मदृष्ट्या अनन्दः, तस्मात् अनन्दः अन्धः च इति। श्वेतकेतोः एतद्वचनं श्रुत्वा प्रसन्ना अभवत्। सुवर्चला तं वरयितुं सम्मतापि अभूत्। विवाहाद् अनन्तरं दम्पती कर्माणि कृत्वा धर्मप्रजां प्राप्नुतः स्म। तदनन्तरं स्वारस्यकरः घट्टः विद्यते। अनयोः दम्पत्योः ब्रह्मविद्याविषयकसंवादः। ततः परं सुवर्चलायाः प्रश्नः, श्वेतकेतोः उत्तरं च दृश्यते। ततः पूर्वं सुवर्चलायाः अन्धः भवेत् अनन्दः भवेत् इति प्रश्नस्य मूलं किम्? सुवर्चलायाः प्रश्नस्य अपि उपनिषदा साम्यं वर्तते। तत्र केनोपनिषदि यच्चक्षुषा न पश्यति येन चक्षुंषि पश्यति तदेव ब्रह्म त्वं विद्धि नेदं यदिदम् उपासते इति वाक्यमस्ति। तस्मात् सुवर्चलायाः ब्रह्मजिज्ञासा विवाहात् पूर्वमेव स्पष्टमस्ति। विवाहात् अनन्तरं श्वेतकेतुः वदति, मम सहधर्मचारिणी भूत्वा वेदोक्तकर्माणि कुरु। नाहं कर्ता इति भावेन तानि कृत्वा ज्ञानाग्निना कर्माणि भस्मसात् कुरु इति त्वम् इति उपदिशति स्म। यानि चोक्तानि वेदेषु तत्सर्वं कुरु शोभने मया सह यथा न्यायं सहधर्मचरी मम न ममेति च भावेन ज्ञानाग्निनिलयेन च अनन्तरं तथा कुर्यास्तानि कर्माणि भस्मसात्। इदं वचनं भगवद्गीतावचनं स्मारयति। यथैधांसि समिदोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति। इदानीं दम्पत्योः संवादस्य विषये पश्यामः। सुवर्चलायाः प्रथमः प्रश्नः वर्तते, द्विजोत्तम को भवान् इति। ततः श्वेतकेतुः वदति, द्विजोत्तमा इति आह्वयसि तस्मात् कं पृच्छसि इति। सुवर्चलायाः उत्तरम्, अहं हृदये शयानं पृच्छामि इति। अत्र छान्दोग्ये दहरविद्याविषयेऽपि वर्तते। यदिदम् अस्मिन् ब्रह्मपुरे, ब्रह्मपुरं नाम शरीरं, शरीरे दहरं पुण्डरीकं, दहरं नाम हृदयं, हृदये यद् अन्तः अस्ति तदन्वेष्टव्यम् इति तत्र वर्तते। तादृशवचनम् अत्रापि अस्ति। पुनः श्वेतकेतुः वदति, गोत्रादिविषयाः आत्मानं न स्पृशन्ति इति, शरीररक्षणम् एव तत् इति। द्वितीयः प्रश्नः, विविधकर्मकलापानां प्रयोजनं किम्? ज्ञानम् एकत्र उक्तं, कर्म अन्यत्र उक्तं, विरोधः एव भाति इति अर्जुनस्य प्रश्नः इव अत्र सुवर्चलायाः प्रश्नः अपि। विविधकर्मकलापानां प्रयोजनं किम् इति सा पृच्छति। तत्र श्वेतकेतोः उत्तरं, न बुद्धिभेदं जनयेत् ज्ञानं कर्मसङ्गिनां यद्यदाचरति श्रेष्ठः तस्मात् गृहस्थेन कर्म न त्यक्तव्यं त्यक्तकर्मगृहस्थानाम् अधोगतिरिति समर्थनम् इत्यादीनि वचनानि श्वेतकेतुना उच्यन्ते। भगवत्पादैः अपि अत्र छान्दोग्यभाष्ये इदमेव सूच्यते।
ये ब्रह्मज्ञानिनः अर्चनादिमार्गेण गच्छन्ति केवलं ये कर्म कुर्वन्ति धूमादिमार्गेण चन्द्रलोकं नाम स्वर्गलोकं गच्छन्ति मार्गद्वयपरिभ्रष्टानाम् अधोगतिरुक्ता इति। तस्मात् गृहस्थेन कर्म न त्यक्तव्यम् इति शास्त्रे सर्वत्र विद्यते। ततः परम् अन्यदपि अस्ति। अत्र प्रश्नः सुवर्चला शब्दः कः, अर्थः कः, शब्दार्थयोः सम्बन्धः कः इति पृच्छति। श्वेतकेतुः वर्णानां क्रमेण परिवर्तनेन उच्चारणयोग्यं यद् स एव शब्दः इत्युक्त्वा शब्दार्थयोः आत्यन्तिकी सम्बन्धः नास्ति इति वदति। तयोः सम्बन्धः पुष्करे तोयमेव अस्ति इति दृष्टान्तमपि तेन उच्यते। पुष्करं नाम कमलस्य पर्णम्। तस्य प्रथमवाक्येन यद्यपि गकार औकार विसर्जनीयाः इत्येव शब्दाः इति भगवान् उपवर्षः इति शबरभाष्यवचनं स्मर्यते, किन्तु शब्दार्थयोः आत्यन्तिकसम्बन्धः नास्ति इति उक्तश्चेत् तत् कथम् अवगम्यते इति प्रश्नः उदेति। सुवर्चला अपि इदं पृच्छति, कथं शब्दः अस्ति चेत् अर्थः अस्ति एव, तस्मात् कथम् उच्यते इति तस्याः प्रश्नः। तदा श्वेतकेतुः स्पष्टीकरोति, शब्दार्थयोः मध्ये सम्बन्धः वाचकवाच्यभावसम्बन्धः इति। अत्र तस्य वचनस्य तात्पर्यं शब्दः वेदः, अर्थः परब्रह्म, तस्य वाचकप्रणवः इत्यादिवत्। पुनः सुवर्चला पृच्छति, अहम् इति शब्देन किं निर्दिष्टं वर्तते? अहम् अस्मि इति उच्यमाने सति आत्मा एव निर्दिष्टः किल इति। तस्माद् अहं शब्दस्य वाचकत्वम् आत्मनः वाच्यम् इति वा इति तस्याः प्रश्नस्य आशयः। श्वेतकेतुः पुनः औपनिषदं सत्यं वदति, न वर्तन्ते परे चिन्त्ये वाचः सगुणलक्षणाः इति। अत्र सूचनं किम् इति चेत्, यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति श्रुतिवचनं। वाचा ब्रह्म न प्राप्तुं शक्यते इत्येव तस्य तात्पर्यः। इत्थं तौ दम्पती गृहस्थाश्रमे स्तः इति उपाख्यानसमाप्तिः वर्तते। अस्माद् उपाख्यानात् किं किं जानीमः? वेदोक्तस्य श्वेतकेतोः कथायां महाभारते सम्पूर्णताप्राप्तिः वर्तते इति। तत्र तस्य ब्रह्मचर्यजीवनं दृष्टं श्रुतौ। अत्र महाभारते तस्य गृहस्थाश्रमजीवनं वर्णितम्। विवाहः लौकिकबन्धो न धार्मिकबन्धः एव इति स्थापनम्। ब्रह्मविद्याप्राप्तेः गृहस्थाश्रमोऽपि उचितं क्षेत्रमेव, विशेषतया निष्काम्यकर्मद्वारा इति कथनं स्त्रीणां जिज्ञासयाः उदाहरणं सुवर्चला। अयं च विषयः मैत्रेयी ब्राह्मणे याज्ञवल्क्यमैत्रेयी संवादः इव अस्ति। शब्दार्थसम्बन्धविषये श्वेतकेतोः पक्षे शब्दः वेदः, अर्थः ब्रह्म इति तात्पर्यकथनम्।